तस्मै पाणिनये नमः। वाक्यकारं मुररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रीगुरुभ्यो नमः। अस्तु, तत्र रामः रामौ रामाः इति रूपसिद्धिः। तत्र रामाः इत्यत्र प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः भवति। ततश्च रामासिति रूपं, पुनः सकारस्य ऋत्वे विसर्गे च रामाः इति रूपं सिद्ध्यति। तत्र आशङ्का कृता यत् अतो गुणे इति सूत्रेण पररूपं कुतः न भवति इति तत्र विचारः प्रवृत्तः। तत्र कश्चित् अन्म्यूट् मध्ये अस्ति। सर्वे म्यूट् कुर्वन्तु। अस्तु, तत्र अतो गुणे इति सूत्रं तत्र दृष्टमासीत्। अपदान्तात् अकारात् गुणे परतः पररूपम् एकादेशः स्यात्। अपदान्तः अकारः, तदुत्तरं यदि गुणवर्णाः भवन्ति चेत् पूर्वपरयोर्वर्णयोः स्थाने पररूपम् एकादेशः स्यात् इति तस्य सूत्रस्य अर्थः। इति प्राप्ते परत्वात् पूर्वसवर्णदीर्घः। अतो गुणे इति हि पुरस्ताद् अपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति न्यायेन अकस्सवर्णे दीर्घः इत्यस्यैव अपवादः, न तु प्रथमयोः इत्यस्यापि रामाः। तत्र सर्वादौ अस्माभिः तत्र व्यवस्था ज्ञेया। राम अस्यति दशाय सर्वप्रथमं तत्र अकस्सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घः प्राप्नोति। सवर्णदीर्घे प्राप्ते तं सवर्णदीर्घं बाधते अतो गुणे इति पररूपम्। अतो गुणे इति प्राप्तं पररूपं बाधते प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घः। ततश्च तत्र रामाः इति रूपं सिद्ध्यति। तत्र अकस्सवर्णे दीर्घः इति सामान्यसूत्रं भवति, अतो गुणे इति अपवादसूत्रं भवति। इत्थञ्च अपवादत्वात् तत्र अतो गुणे इति सूत्रम् अकस्सवर्णे दीर्घः इति सूत्रं प्रबाध्य प्रवर्तते इति तत्र स्थितिः। इदानीं तत्र सन्देहः क्रियते, यथा अकस्सवर्णे दीर्घः इति सूत्रम् अतो गुणे इति सूत्रम् अपवादत्वेन बाधते, तद्वत् प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घविधायकं सूत्रमपि अतो गुणे इति सूत्रं कुतः न बाधते? यतोहि अतो गुणे इति अपवादसूत्रम् इति भवद्भिः उक्तम्। अपवादसूत्रम् अपवादत्वात् अकस्सवर्णे दीर्घः इति सवर्णदीर्घं बाधित्वा प्रवर्तते। यदि अकस्सवर्णे दीर्घः इति सूत्रं बाधते, तर्हि प्रथमयोः पूर्वसवर्णः इति सूत्रमपि बाधेत खलु। कुतः प्रथमयोः पूर्वसवर्णः इति सूत्रं न बाधते अतो गुणे इति सूत्रम् इति तत्र आशङ्का कृता। तस्य समाधानम् उच्यते। इति प्राप्ते परत्वात् पूर्वसवर्णदीर्घः। अतो गुणे इति हि पुरस्ताद् अपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति न्यायेन अकस्सवर्णे दीर्घः इत्यस्यैव अपवादः, न तु प्रथमयोः इत्यस्यापि। तत्र अष्टाध्याय्यां सूत्रक्रमः अस्ति। सर्वादौ अतो गुणे इति सूत्रं, तदनन्तरम् अकस्सवर्णे दीर्घः इति सूत्रं, तदनन्तरं प्रथमयोः पूर्वसवर्णः इति सूत्रं। सर्वादौ अतो गुणे, पुनः अकस्सवर्णे दीर्घः, पुनः प्रथमयोः पूर्वसवर्णः इति सूत्रक्रमः अष्टाध्याय्यां वर्तते। तत्र काचित् परिभाषा वर्तते। पुरस्ताद् अपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति काचित् परिभाषा। पुरस्ताद् अपवादाः, पुरस्ताः नाम पूर्वं पठिताः इत्यर्थः। अष्टाध्याय्यां पूर्वं पठिताः अपवादाः अनन्तरान् विधीन् बाधन्ते। अनन्तरान् नाम स्व अव्यवहित उत्तरान्। स्व अव्यवहिते यत् सूत्रं भवति तदेव सूत्रं बाधते, न तु तदुत्तरसूत्रान्। इदानीं सूत्राणि इति न सूत्राणि। तत्र पश्यन्तु, तत्र अकस्सवर्णे अतो गुणे इति सूत्रमस्ति, पुनः अकस्सवर्णे दीर्घः इति सूत्रमस्ति, तदनन्तरं प्रथमयोः पूर्वसवर्णः इति सूत्रमस्ति।
इदानीम् अतो गुणे इति सूत्रम् अपवादसूत्रम् इति अस्माभिः कथ्यते. इदानीम् इदम् अपवादसूत्रं कं बाधते? किम् अकस्सवर्णे दीर्घः इति सूत्रं बाधते वा, अथवा प्रथमयोः पूर्वसवर्णः इति सूत्रं बाधते वा, अथवा उभयं बाधते वा इति तत्र सन्देहः. तत्र एषा परिभाषा व्यवस्थापिका भवति. किं बोधयति? पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते, पूर्वं पठिताः. इदानीं सर्वप्रथमं पठ्यते अपवादसूत्रम्, अतो गुणे इति सूत्रं. तच्च सूत्रं स्व अव्यवहितम् अपवादसूत्रमेव बाधते. स्व अव्यवहितं नाम अतो गुणे इति सूत्रात् अनन्तरवर्ति सूत्रमस्ति अकस्सवर्णे दीर्घः इति सूत्रम्. अकस्सवर्णे दीर्घः इति सूत्रं. तदनन्तरम् अस्ति प्रथमयोः पूर्वसवर्णः इति सूत्रम्. इत्थञ्च अतो गुणे इति सूत्रम् अकस्सवर्णे दीर्घः इति सूत्रमेव बाधते, न तु तदुत्तरं प्रथमयोः पूर्वसवर्णः इति सूत्रम्. भवद्भिः आक्षेपः कृतः, यथा अतो गुणे इति सूत्रम् अकस्सवर्णे दीर्घः इति सूत्रं बाधते, तद्वत् प्रथमयोः पूर्वसवर्णः इति सूत्रमपि बाधेत खलु इति चेत् तत्र सामर्थ्यं तस्य नास्ति. पूर्वं पठिताः पुरस्तादपवादाः अनन्तरानेव विधीन् बाधन्ते नोत्तरान् इति परिभाषा तत्र व्यवस्थापिका भवति. अतः अतो गुणे इति अपवादसूत्रं स्व अव्यवहितस्थले, तन्नाम स्वस्मात् अनन्तरं यद् सूत्रमस्ति, स्वसमीपे यत् सूत्रमस्ति अकस्सवर्णे दीर्घः इति सूत्रं तमेव बाधते, न तु व्यवहितं. व्यवहितं नाम बहुदूरे अस्ति. बहुदूरं नाम अत्र इति न, अष्टाध्याय्याम् इत्यर्थः. सूत्राणां तु चेतनत्वं नास्ति. अतः बहुदूरे नाम तर्हि मुम्बैनगरे वा इति न प्रष्टव्यम्. अत्र अष्टाध्याय व्यवहितत्वात् प्रथमयोः पूर्वसवर्णः इति सूत्रं न बाधते. अतः तत्र राम अस्ति दशायाम् आदौ अकस्सवर्णे दीर्घः इति सूत्रं प्राप्नोति, बाधित्वा अतो गुणे इति सूत्रं प्राप्नोति, तदपि बाधित्वा परत्वात् प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घः प्रवर्तते, रामाः इति रूपं च सिद्ध्यति. पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति न्यायेन अकस्सवर्णे दीर्घः इत्यस्यैव अपवादः, न तु प्रथमयोः इत्यस्यापि रामाः. तदनन्तरम् इत्थञ्च रामः रामौ रामाः इति रूपं सिद्धम्. इतः परं सम्बोधनप्रथमा इति उच्यते. तत्र राम इत्येव शब्दः, सम्बोधने अपि तत्र प्रथमा विभक्तिप्रत्ययाः एव भवन्ति. हे इति सम्बोधनद्योतकः शब्दः, हे राम इति दशाय, तस्मात् सुप्रत्ययः क्रियते. हे राम सु, तत्र अनुबन्धलोपे सति हे राम सु इति स्थिते तत्र किञ्चित् सूत्रं कथ्यते, एकवचनं सम्बुद्धिः इति सूत्रं. सम्बोधने प्रथमाया एकवचनं सम्बुद्धिसंज्ञं स्यात् इति तस्य सूत्रस्य अर्थः. तत्र सम्बोधने या प्रथमा विभक्तिः एकवचनप्रत्ययः सु इति, तस्य काचित् संज्ञा दीयते, सम्बुद्धिरिति संज्ञा. सा संज्ञा एकवचनं सम्बुद्धिः इति सूत्रेण दीयते. सम्बोधने प्रथमायाः एकवचनं, प्रथमा विभक्ति एकवचनप्रत्ययः, द्विवचन पुनः बहुवचनप्रत्यय औ प्रत्ययस्य जस् प्रत्ययस्य च एषा संज्ञा नास्ति. केवलं सम्बोधनप्रथमायाः एव एषा संज्ञा, सम्बुद्धिरिति संज्ञा. एकवचनं सम्बुद्धिः, सम्बोधने प्रथमायाः एकवचनं सम्बुद्धिसंज्ञं स्यात्. इत्थञ्च हे राम सु इति अस्ति, तत्र सु इति यः प्रत्ययः एकवचनप्रत्ययः, तस्य सम्बुद्धिरिति संज्ञा भवति अनेन सूत्रेण, एकवचनं सम्बुद्धिः इति सूत्रेण. ततश्च किं भवति इति चेत् तत्र किञ्चित् सूत्रं कथ्यते, एङ् ह्रस्वात् सम्बुद्धेः. येङन्तात् ह्रस्वान्तात् अङ्गाच्च हल् लुप्यते सम्बुद्धेश्चेत् इति तस्य सूत्रस्य अर्थः लिखितः. इदानीं तत्र सम्बुद्धिसंज्ञकः यः प्रत्ययः सु इति प्रत्ययः, तस्य लोपः कर्तव्यः. सः लोपः अनेन सूत्रेण विधीयते. एङ् ह्रस्वात् सम्बुद्धेः इति सूत्रेण विधीयते. सूत्रस्य कः अर्थः? तत्र सूत्रे एङ् ह्रस्वात् सम्बुद्धेः, एङ् ह्रस्वात् सम्बुद्धेः इति पदद्वयं वर्तते.
एङ् ह्रस्वात् एङ् नाम एङ् वर्णः ए ओ एङ् इति प्रत्याहारः ए शब्द एकारः पुनः ओकारः ए पुनः ओङ् पुनः ह्रस्ववर्णाः नाम अकारः इकारः उकारादयः ह्रस्ववर्णाः एङ् वर्णाः ह्रस्ववर्णाः तर्हि एङ् पुनः ह्रस्वः इति विशेषणं विशेष्यं किम् यतोहि एङ् स्वतन्त्रः किमपि नास्ति एङ् वर्णात् परत्र सम्बुद्धिप्रत्ययः भवितुं नार्हति केवल एकारात् परं पुनः अकारात् परं सम्बुद्धिसंज्ञकः प्रत्ययः न भवति अतः सूत्रे तावत् एङ् इति अस्ति ह्रस्वः इति अस्ति तर्हि अत्र सूत्रार्थः कथं वक्तव्यः इति चेत् एङ् पुनः ह्रस्वः इति पदद्वयमपि विशेषणं तस्य विशेष्यं भवति अङ्गम् तत्र यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम् इति कथ्यते अङ्गं विशेष्यं भवति तस्य विशेषणम् एङ् पुनः ह्रस्वः तत्र किञ्चित् सूत्रमस्ति येन विधिस्तदन्तस्य इति सूत्रं विशेषणं तदन्तस्य संज्ञा स्यात् इति तस्य सूत्रस्य अर्थः इत्थञ्च येन विधिस्तदन्तस्य इति सूत्रेण विशेषणे तदन्तविधिर्भवति एङन्तात् ह्रस्वान्तात् उभयत्रापि तदन्तविधिः भवति एङन्तात् ह्रस्वान्तात् अङ्गात् एङन्तं किम् एङन्तं नाम अङ्गं ह्रस्वान्तं किं ह्रस्वान्तं नाम अङ्गं यद्यपि अन्तशब्दः सूत्रे नास्ति सूत्रे तु एङ् ह्रस्वादित्येव अस्ति परन्तु एङ् पुनः ह्रस्वः इति द्वयोः अपि विशेषणत्वात् येन विधिस्तदन्तस्य इति सूत्रेण तत्र तदन्तविधिर्भवति ततश्च एङन्तात् ह्रस्वान्तात् अङ्गात् परत्र यः सम्बुद्धिसंज्ञकः प्रत्ययः तदवयवस्य हलः लोपः भवति एङन्तात् ह्रस्वान्तात् अङ्गात् हल लुप्यते सम्बुद्धेश्चेत् सम्बुद्धिसंज्ञकः यः प्रत्ययः तस्य अवयवभूतः यः हल् वर्णः तस्य लोपः भवति इदानीम् अत्र पश्यतु हे राम सु इति अस्ति हे राम इति अङ्गम् अन्ते कः वर्णः अस्ति मकारोत्तरम् अकारः अस्ति सः ह्रस्वः अतः ह्रस्वान्तमङ्गम् ह्रस्वान्त अङ्गात् परत्र सुप्रत्ययः अस्ति सुप्रत्ययः तत्र अनुबन्धलोपे सु इति शिष्यते तस्य सम्बुद्धिसंज्ञापि अस्ति एकवचनं सम्बुद्धिरिति सूत्रे इत्थञ्च सः सकारः सम्बुद्धिसंज्ञकः अतः सम्बुद्धिसंज्ञकः यः प्रत्ययः तस्य अवयवभूतः यः हल्वर्णः सकारः तस्य लोपः भवति एङ् ह्रस्वात् सम्बुद्धेः इति सूत्रेण एङन्तस्य तु इदम् उदाहरणं न अत्र एङ् वर्णः नास्ति अत्र ह्रस्ववर्णः अस्ति इत्थञ्च हे राम सु इति दशायां तत्र ह्रस्वान्तादङ्गात् परत्र विद्यमानः यः सकारः तस्य अनेन सूत्रेण लोपः भवति ततश्च हे राम इति रूपं सिद्ध्यति सुप्तिङन्तं पदं यद्यपि प्रत्ययः लुप्तः तत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण प्रत्ययलक्षणेन प्रत्ययम् आदाय सुप्तिङन्तं पदम् इत्यनेन तत्र पदसंज्ञा वक्तव्या इत्थञ्च हे राम इति रूपं सिद्ध्यति एङन्तात् ह्रस्वान्तात् अङ्गात् हल लुप्यते सम्बुद्धेश्चेत् सम्बुद्ध्याक्षिप्तस्य अङ्गस्य एङ् ह्रस्वाभ्यां विशेषणा नेह हे कतरत्कुलेति अत्रैव महान् विषयः अस्ति अत्र तु संक्षेपेण वक्तव्यं परन्तु अत्र मनोरमायां वा भवतु शेखरे वा भवतु महान् अंशः अत्र चर्चितः महान् विषयः अत्र अस्ति तत्र कश्चन विषयः कथ्यते सम्बुद्ध्याक्षिप्तस्य अङ्गस्य एङ् ह्रस्वाभ्यां विशेषणा नेह हे कतरत्कुल इति भवद्भिः किमुक्तम् अत्र एङ् पुनः ह्रस्वः इति विशेषणं तस्य विशेष्यं भवति अङ्गम् इति भवद्भिः उक्तं सम्यक् ओम् अङ्गीक्रियते परन्तु अङ्गम् इति अर्थः कथं लब्धः इति चेत् अङ्गस्य इति सूत्रेण अङ्गस्य उपलब्धिः वस्तुतः वक्तव्या अङ्गस्य इति सूत्रं वस्तुतः अष्टाध्याय्यां कुत्र वर्तते इति चेत् षष्ठाध्यायस्य चतुर्थे वर्तते चतुर्थपादः अङ्गस्य इति अधिकारः वर्तते
यदि तस्मिन् अधिकारे सूत्राणि पठ्यन्ते, तस्मिन् अधिकारे यानि सूत्राणि सन्ति तत्र सर्वत्रापि अङ्गस्य इति अनुवृत्तिर्भवति, अङ्गस्य इति विशेषवाचकं पदं तत्र वक्तुं शक्यते। परन्तु इदं सूत्रं कुत्र अस्ति? सूत्रसङ्ख्यां पश्यन्तु। एङ् ह्रस्वात् सम्बुद्धेः इति सूत्रं कुत्र अस्ति? षष्ठाध्यायस्य प्रथमे अस्ति। अङ्गाधिकारे इदं सूत्रं नास्ति एव। अङ्गाधिकारस्तावत् चतुर्थपादे, षष्ठाध्यायस्य चतुर्थपादे अस्ति। परन्तु इदं सूत्रं तु प्रथमपादे अस्ति, अङ्गाधिकारे नास्ति। तर्हि अङ्गस्य इति विशेषवाचकं पदं कथं लब्धम् इति तत्र सन्देहः। अङ्गस्य इति न लभ्यते एव खलु, यतोहि अङ्गाधिकारे यदि इदं सूत्रं चेत् तदानीम् अङ्गस्य इति विशेषवाचकं पदम् इति वक्तुं शक्यते स्म। परन्तु इदं सूत्रम् अङ्गाधिकारे नास्त्येव। तर्हि कथं भवद्भिः सूत्रार्थः वर्णितः? एङन्तात् ह्रस्वान्तात् अङ्गात् इति कथम् अर्थः भवद्भिः उपपादितः? अङ्गस्य इति विशेषवाचकं पदं स्वीकृत्य एनविधिस्तदन्तस्य इति तदन्तविधिं संसाध्य एङन्तात् ह्रस्वान्तात् अङ्गात् इत्यादि अर्थः कथं वर्णितः इति तत्र सन्देहः। तत्र कथ्यते सत्यं, वस्तुतः इदं सूत्रम् अङ्गाधिकारे नास्ति, अतः अङ्गस्य इति विशेषवाचकपदम् अत्र नोपलभ्यते। अथापि उपलभ्यते। कथम् उपलभ्यते इति चेत् एङ् ह्रस्वात् सम्बुद्धेः इति अस्ति। सम्बुद्धिरिति शब्देन अङ्गं लभ्यते। सम्बुद्धिः नाम किं? सम्बुद्धिः नाम कः? सम्बोधन प्रथमा विभक्तिः खलु। इदानीं सम्बुद्धिः नाम प्रथमा सम्बोधने विहित प्रथमा विभक्तेः सम्बुद्धिरिति संज्ञा। एषः सम्बुद्धिः, सम्बुद्धिसंज्ञकः प्रत्ययः कस्मात् विधीयते? प्रत्ययाः कस्मात् विधीयन्ते? किं वर्णात् विधीयन्ते वा? नास्ति। परह्यः अस्माभिः उक्तं यद्वा प्रातिपदिकात् यद्वा धातोः। प्रकृते तु धातोः प्रसक्तिर्नास्ति। प्रातिपदिकं नाम किम्? अङ्गम् इत्येव। प्रातिपदिकम् इस् इक्वल् टु अङ्गं। यः प्रत्ययः यस्मात् विधीयते तदादिशब्दस्वरूपं तस्मिन् प्रत्यये परे अङ्गसंज्ञं स्यादिति उच्यते। अङ्गम् इस् इक्वल् टु प्रातिपदिकम् इत्येव अभिप्रायः। इदानीं यद्यपि इदं सूत्रम् अङ्गाधिकारे नास्ति, अतः अङ्गस्य इति उपलब्धिः अत्र वस्तुतः उपपादयितुं न शक्यते। अथापि सूत्रे सम्बुद्धिरिति शब्दः अस्ति खलु, एङ् ह्रस्वात् सम्बुद्धेः। सः सम्बुद्धिसंज्ञकः प्रत्ययः कस्मात् भवितुमर्हति? अङ्गादेव भवितुम् अर्हति। अतः सम्बुद्धिरिति शब्देन अत्र अङ्गस्य आक्षेपः भवति, न तु तत्र अनुवृत्तिः। अनुवृत्तिश्चेत् तदानीम् अङ्गाधिकारे इदं सूत्रं पठितं स्यात्। अत्र अनुवृत्तिः न उच्यते। सम्बुद्धिरिति शब्देन अङ्गस्य आक्षेपः अत्र क्रियते। आक्षेपः नाम तस्य उपस्थितिः इत्यर्थः, उपस्थितिवर्णनं क्रियते। अतः सम्बुद्धिसंज्ञकः प्रत्ययः अङ्गादेव परत्र भवति इति हेतोः अत्र अङ्गस्य आक्षेपः क्रियते। इत्थञ्च अङ्गमिति आक्षेपलभ्यं विशेष्यं, तस्य विशेषणम् एङन्तं पुनः ह्रस्वान्तम्। अतः तत्र तदन्तविधिः क्रियते। एङन्तात् ह्रस्वान्तात् अङ्गात् हल् लुप्यते। अतः भवतां यः आक्षेपः अस्ति सः असमीचीनः। तत्र उत्तरं तु अस्ति एव। किमर्थम् एवं वक्तव्यम्? अङ्गात् इति मास्तु। एङन्तात् ह्रस्वान्तात् सम्बुद्ध्यवयवस्य हलः लोपः भवति इत्येव उच्यतां। का हानिः? एङन्तात् ह्रस्वान्तात् अङ्गात् इति मास्तु। तस्मात् परत्र विद्यमानस्य सम्बुद्ध्यवयवस्य हलः लोपः भवति। इदानीं हे राम सु इति अस्ति, अन्ते कः वर्णः अस्ति? ह्रस्वर अकारः अस्ति। तस्मात् परत्र सम्बुद्धिसंज्ञकः सुप्रत्ययः अस्ति, तस्य अवयवः यः हल् वर्णः तस्य लोपः क्रियतां। का हानिः? अङ्गस्य आक्षेपः कुतः इति चेत् तत्र समाधानमुच्यते। हे कतरत् कुला इति किञ्चित् तत्र कश्चन प्रयोगः। हे कतरत् इति प्रयोगः, कुल इति अत्र नपुंसकत्वस्फोरणाय अत्र कुलशब्दः पठितः। हे कतरत् इति शब्दः। वस्तुतः तत्र कतरा इति शब्दः।
ह्रस्व अकारान्तः कतर इति शब्दः नपुंसकलिङ्गे विद्यमानः शब्दः तस्मात् सुप्रत्यये संबोधने सुप्रत्यये कृते कत हे कतर सु इति दशायां तत्र किञ्चित् सूत्रं पठ्यते अदड्डतरादिभ्यः पञ्चभ्यः इति सूत्रम् अदड्डतरादिभ्यः पञ्चभ्यः तत्र अग्रे आगच्छति नपुंसकलिङ्गप्रकरणे आगच्छति दतरादिभ्यः पञ्चभ्यः दतरादयः पञ्चशब्दाः सर्वनामगणे पठिताः तेषां शब्दानाम् अदड्डिति आदेशः भवति अकारः दकारः डकारः आ द ड दा नाम तत्र अकारः नास्ति आदौ अकारः अनन्तरं दकारः अनन्तरं डकारः अद ड इति कश्चन आदेशः अदड् इति आदेशः कस्य उच्यते इति चेत् एतेभ्यः परः यः सुप्रत्ययः प्रत्ययस्य उच्यते अदड् इति आदेशः उच्यते इदानीं कतरशब्दः अस्ति कतरशब्दात् सुप्रत्ययः अस्ति तस्य अदड् इति आदेशः उच्यते तत्र अदड् इत्यत्र अन्तिमः यः डकारः अस्ति तस्य हलन्त्यम् इत्यनेन इत्संज्ञा भवति अद् इति अवशिष्यते इदानीं कतर सु इति आसीत् कतर स पुनः सु इत्यस्य स्थाने अद् इति आदेशः कतर अद् इति जातम् इदानीं तत्र भ्वादिप्रकरणे भविता इति रूपसिद्धि वर्णनावसरे अस्माभिः काचित् पङ्क्तिः उद्धृता डित्वसामर्थ्यात् अभस्यापि टेर् लोपः सा एव पङ्क्तिः अत्रापि स्वीकरणीया अत्र अदड् इति आदेशस्य डित्वमस्ति डित्वं यतोहि डकारः इति यस्य सः डित्वसामर्थ्यात् अभस्यापि इदानीं प्रकृते प्रातिपदे राम कतर इत्यस्य भसंज्ञा वक्तुं न शक्यते भसंज्ञा कदा वक्तुं शक्यते अजादिप्रत्ययः यदि परत्र भवति चेदेव भसंज्ञायाः निरूपणम् अत्र कर्तुं शक्यते इदानीं तु सुप्रत्ययः अस्ति सुप्रत्यये सति तत्र भसंज्ञा वक्तुं न शक्यते यद्यपि अदड् इति आदेशोत्तरं वक्तुं शक्यते परन्तु अत्र भसंज्ञा नास्ति अत्र सुडनपुंसकस्य इत्यनेन सर्वनामस्थानसंज्ञा भवति एतद्विहाय अन्यत्रैव यचिभम् इति सूत्रस्य अवकाशः अतः कथञ्चिदपि अत्र भसंज्ञायाः उपपादनं कर्तुं न शक्यते परन्तु डित्वं कृतम् अदड् इत्यत्र डित्वं कृतं तस्य किं प्रयोजनम् इति चेत् टिलोप एव प्रयोजनम् टिलोपविधायकं सूत्रं तु टेः इति सूत्रं टेः इति सूत्रप्रवृत्त्यर्थं भसंज्ञा अपेक्षिता अतः टेः इति सूत्रेण अत्र टिलोपः कर्तुं न शक्यते परन्तु डित्वं कृतम् अदड् आदेशस्य डित्वं कृतमिति हेतोः डित्वसामर्थ्यात् अभस्यापि भसंज्ञा विरहेपि अत्र टिलोपः भवति कतर इत्यत्र टिभागः कः कतर इत्यत्र केवल अकारः कतर इत्यत्र अकारः ततश्च कतर पुनः अद् योजिते किं भवति कतरद् इति रूपं सिद्ध्यति कतरद् अत्र इदानीं शङ्का इदानीं किमुच्यते येङन्तात् ह्रस्वान्तात् अङ्गात् हल् लुप्यते इति यथाश्रुतसूत्रे अर्थः स्वीक्रियते इदानीम् अङ्गस्य इति नास्ति ह्रस्वान्तात् परस्य सम्बुद्ध्यवयवस्य हलः लोपः अङ्गात् इति नास्ति यदि एवं सूत्रार्थः क्रियेत तर्हि कतरद्दित्यत्र दकारस्य लोपप्रसङ्गः यतोहि अत्र पश्यन्तु तद् विभज्यैव द्रष्टव्यं कतर् अद्दिति अस्ति कतर् अद् रकारो रेफोत्तरं यः अकारः सः प्रकृत्यवयवः सः लुप्तः टिलोपेण सः लुप्तः यः अकारः श्रूयते सः प्रत्ययस्यैव अवयवः न तु सः प्रातिपदिकस्य अवयवः इदानीं यदि ह्रस्वान्तात् अङ्गात् इति यदि नोक्तं केवलं ह्रस्वान्तात् परस्य सम्बुद्ध्यवयवस्य दकारस्य लोपः अथवा सम्बुद्ध्यवयवस्य हलः लोपः इति यदि उच्यते तर्हि कतरद्दित्यत्रापि दकारस्य लोपप्रसङ्गः कथम् इति चेत् कतर इत्यत्र अन्ते ह्रस्वः अस्ति ह्रस्वात् परं दकारः अस्ति ततश्च तस्य लोपप्रसङ्गः परन्तु यदि अङ्गात् इति उच्यते तर्हि सः ह्रस्वः यः अकारः अङ्गसंज्ञकः न भवति यतोहि सः अकारः प्रत्ययसम्बद्धः भवति अङ्गं किं कतर् इत्येव अङ्गम्
यतोहि तत्र अकारस्य लोपः कृतः कतर् इत्येव अङ्गम् तत्र ह्रस्वान्तात् अङ्गात् परस्य इति वक्तुमेव न शक्यते कतर् इति रेफान्तमङ्गं न तु ह्रस्वान्तमङ्गम् अतः अङ्गात् इति यदि उक्तं चेत् तर्हि लोपः न प्राप्नोति यदि अङ्गात् इति नोच्यते तर्हि कतरद्दित्यत्र दकारस्य लोपः प्राप्नोति अतः अङ्गस्य आक्षेपः अवश्यं कर्तव्यः तच्च विशेषत्वेन अत्र अन्वेति ततश्च ह्रस्वान्तात् एङन्तात् ह्रस्वान्तात् अङ्ग हल् लुप्यते सम्बुद्धेश्चेदिति सूत्रार्थः तत्र युज्यत एव तदेव लिख्यते सम्बुद्ध्याक्षिप्तस्य प्रथमः यः आक्षेपः कृतः तस्य समाधानं यद्यपि इदं सूत्रम् अङ्गाधिकारे नास्ति अथापि अङ्गस्य इति अत्र प्रसक्तं कथं प्रसक्तम् इति चेत् सम्बुद्धिरिति शब्देन सम्बुद्ध्याक्षिप्तस्य अङ्गस्य एङ् ह्रस्वाभ्यां विशेषणात् किञ्च अङ्गादिति पदम् अत्र अवश्यम् अपेक्षितमेव यदि अङ्गादित्यस्य आक्षेपः न क्रियते तर्हि हे कतरत् कुल इत्यत्र तत्र दकारः दकारस्य चर्त्वे कतरत् इति भवति तत्र दकारस्य लोपप्रसङ्गः परन्तु वस्तुतः दकारस्य लोपः न भवति कतरत् इत्येव तत्र रूपं तिष्ठति अतः अवश्यं तत्र अङ्गस्य आक्षेपः कर्तव्यः यद्यपि एकवारम् उक्तं न ज्ञायते परन्तु अत्र व्याख्यानादिकं पठन्ति चेत् सम्यक् ज्ञायते भवद्भिः तत्र गुरुकुलस्वाध्यायः इति अस्ति अतः केवलं बोधनं स्व अध्ययनं कर्तव्यं किमर्थं कर्तव्यमिति मा पृच्छन्तु यदि युष्माकम् अपेक्षितं चेत् पुनः एकवारं शृण्वन्तु तत्र व्याख्यानादिकं पठन्ति चेत् सम्यक् बोधः भवति सम्बुद्ध्याक्षिप्तस्य अङ्गस्य एङ् ह्रस्वाभ्यां विशेषणा नेह हे कतरत् कुल इति कुल इति शब्दस्य किमपि स्वारस्यं नास्ति तत्र कतरशब्दः नपुंसकलिङ्गे विद्यमानः इति ध्वनयितुं तत्र कुलशब्दस्य उपादानं कृतं वर्तते हे कतरत् कुलेति हे राम हे रामौ हे रामाः तत्र हे राम इत्यत्रैव विशेषः सम्बोधनप्रथमायामेव सम्बुद्धिसंज्ञा भवति पुनः एङ् ह्रस्वा सम्बुद्धेः इति सूत्रेण सु इत्यस्य लोपः भवति हे राम पुनः हे रामौ इत्यत्र विशेषः नास्ति यथा पूर्वं तत्र रामशब्दः तस्मात् औ प्रत्ययः तत्र आदौ वृद्धिरेचि इति प्राप्नोति तद् बाधित्वा प्रथमयोः पूर्वसवर्णः इति प्राप्नोति नादिचि इति तस्य प्रतिषेधः भवति पुनः वृद्धिरेचि इति सूत्रं प्रवर्तते हे रामौ पुनः हे रामाः रामाः इत्यत्रापि सा एव कथा जस् प्रत्ययः प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः ಏನೇ ಕತಮಃ ಇತ್ಯರ್ಥ ಎಷ್ಟನೇವನು ಕತರದ್ ಕತರತ್ ಕುಲಂ ಎಷ್ಟನೇವನು ಕತರದ್ ಯಾವ ಕುಲ ಎಂಬ ಅರ್ಥದಲ್ಲಿ ಏನ್ ಗ್ರಹಣಂ ಕಿಂ ಹೇ ಹರೇ ಹೇ ವಿಷ್ಣು अत्र हे राम इत्यत्र केवलं ह्रस्वान्तादङ्गात् परत्र सम्बुद्ध्यवयवस्य हलः लोपः इत्यस्य इदम् उदाहरणं तर्हि एङन्तादङ्गात् परत्र परः यः सम्बुद्ध्यवयवः तस्य लोपः इत्यस्य किम् उदाहरणम् इति चेत् तदपि उदाहरणं दीयते हे हरे हरिशब्दः हरिशब्दात् सम्बोधनप्रथमायां सुप्रत्ययः सुप्रत्यये सति तत्र किं प्राप्नोति हरिशब्दस्य गिसंज्ञा अस्ति हरि इति शब्दः इकारान्तशब्दः हरे इति कथं जातं केन आद्गुणः कुत्र घेर्ङिति ङित् प्रत्ययः अपेक्षितः अत्र ङित् प्रत्ययः नास्ति एव सुप्रत्ययः अस्ति केन गुणः गुणसंज्ञाविधायकानि अल्पानि सूत्राणि सन्ति आद्गुणः न घेर्ङिति इति न ह्रस्वस्य गुणः इति सूत्रे ह्रस्वस्य गुणः इति सूत्रेण तत्र गुणः क्रियते ह्रस्वस्य गुणः भवति ततश्च तत्र हरिशब्दः अस्ति तस्य गुणे सति हरे इति जातं हरे सु हे हरे सु विष्णुशब्दस्यापि उकारान्तः तत्रापि ह्रस्वस्य गुणः इत्यनेन गुणे सति विष्णु सु इति जायते इदानीं पश्यन्तु हे हरे सु इति दशायां हरे इति अस्ति एकारः अस्ति स च एङ् वर्णः हरे इति अङ्गम्
इत्थञ्च येङन्तात् अङ्गात् परः यः सम्बुद्ध्यवयवः सुप्रत्ययः सम्बुद्ध्यवयवः यः हल् वर्णः तस्य एङ् ह्रस्वात् सम्बुद्धेः इत्यनेन लोपः भवति। ततश्च हे हरे हे विष्णो आदौ तत्र गुणः कर्तव्यः तदानीम् एङन्तत्वं तत्र उपलभ्यते। ततश्च एङन्तात् अङ्गात् परः यः सम्बुद्ध्यवयवः हल् वर्णः तस्य लोपः कर्तव्यः। हे हरे हे विष्णु अत्र हि परत्वात् नित्यत्वात् च सम्बुद्धिगुणे कृते ह्रस्वात् परत्वं नास्ति। अत्र कश्चन संशयः भवति कुतः एङन्तात् अङ्गात् परः यः सम्बुद्ध्यवयवः तस्य लोपः अत्र कर्तव्यः। तत्र हरि इति शब्दः अस्ति विष्णु इति शब्दः अस्ति। हरि इत्यत्र इकारः ह्रस्वो वा दीर्घो वा ह्रस्वः। विष्णु इत्यत्र उकारः ह्रस्वो वा दीर्घो ह्रस्वो। तर्हि ह्रस्वान्तात् अङ्गात् परः यः सम्बुद्ध्यवयवः तस्यैव लोपः कर्तुं शक्यते खलु। कुतः गुणं कृत्वा एङन्तात् ह्रस्व एङन्तात् अङ्गात् इति अर्थम् आदाय पुनः लोपः कर्तव्यः। तत्र निमित्तद्वयमस्ति एङन्तात् अङ्गात् ह्रस्वान्तात् अङ्गात्। गुणकरणात् प्रागेव ह्रस्वान्त अङ्गमादाय तत्र कर्तुं शक्यते खलु इति चेत् न। तस्य समाधानं वदति अत्र हि परत्वात् नित्यत्वात् च सम्बुद्धिगुणे कृते ह्रस्वात् परत्वं नास्ति। तत्र हे हरि सु सु इति दशाय सूत्रद्वयं प्राप्नोति। ह्रस्वस्य गुणः इति सूत्रं प्राप्नोति पुनः एङ् ह्रस्वात् सम्बुद्धेः इति सूत्रं च प्राप्नोति। द्वयोरपि प्राप्तौ किं सूत्रम् अत्र कर्तव्यं तयोः कोलाहलः भवति। अहम् आदौ भवामि इति ह्रस्वस्य गुणः सूत्रं बोधयति अहम् आदौ भवामि इति एङ् ह्रस्व सम्बुद्धेः इति सूत्रम् आगच्छति। तर्हि किं सूत्रम् अत्र कर्तव्यम् इति चेत् तत्र विप्रतिषेधे परं कार्यम् इति किञ्चित् सूत्रमस्ति। तेन सूत्रेण परत्वात् अष्टाध्याय्यां यत् परं सूत्रम् अत्र ह्रस्वस्य गुणः इति सूत्रं परं सूत्रम् अतः ह्रस्वस्य गुणः इति सूत्रमेव आदौ प्रवर्तते। केवलं तदेव निमित्तं न नित्यत्वाच्च इति अपरम् अपि कारणम् उच्यते। नित्यत्वं नाम किम्? ಇಲ್ಲ ನಾವು ಹೇಳಿದ್ವಲ್ಲ ಲೋಪಾಗಮ ನಿತ್ಯವಿಧಿ ನಮ್ಮ ಮನೋರಮದಲ್ಲೆಲ್ಲ ಬಂದಿದೆಯಲ್ಲ ಭಾಷ್ಯದಲ್ಲೇ ಬಂದಿದೆ ಅನ್ಸುತ್ತೆ. ನಿತ್ಯತ್ವಂ ನಾಮ ಕಿಂ ಇದು ನಿಮ್ಮ ನ್ಯಾಯದಲ್ಲಿದ್ದಾಗೆ ನಿತ್ಯತ್ವ ಅನಿತ್ಯತ್ವ ಅಲ್ಲ. ವ್ಯಾಕರಣೆ ನಿತ್ಯತ್ವಸ್ಯ ಕಿಂ ಲಕ್ಷಣ ತದಪಿ ನ ತತ್ರ ಪ್ರಕ್ರಿಯಾಯ ನಿತ್ಯವಿಧಿ ನಿತ್ಯಂ ಸೂತ್ರಂ ಇತಿ ಕಥಂ ನಿರ್ಧಾರ್ಯತೆ. इदं सूत्रं नित्यसूत्रं तत्र किं शब्दानित्यत्वम् अनित्यत्वं न द्वयोः सूत्रयोः मध्ये इदं नित्यसूत्रम् इदम् अनित्यसूत्रम् इति निश्चयः कथं क्रियते. कृताकृतप्रसङ्गी कृत ನೋಡಿ ಹೇಳ್ತಾರೆ कृताकृतप्रसङ्गी नित्यं कः अभिप्रायः उच्यतां कृताकृत सम्यक् उक्तं कः अभिप्रायः. कृते अपि प्रवर्तते अकृते अपि प्रवर्तते इति संक्षेपेण। इदानीं पश्यन्तु अनयोर्मध्ये नित्यं सूत्रं किमिति द्रष्टव्यं। ह्रस्वस्य गुणः एङ् ह्रस्वात् सम्बुद्धेः अनयोर्मध्ये नित्यं सूत्रं किम् इति चेत् ह्रस्वस्य गुणः इति नित्यं सूत्रम्। एङ् ह्रस्वात् सम्बुद्धेः इति सूत्रं कृतं चेदपि प्रवर्तते न कृतं चेदपि प्रवर्तते। यतोहि यदि अस्ति चेत् तस्य समस्या कापि समस्या नास्ति ह्रस्वस्य गुणः इति सूत्रं प्रवर्तते। यदि एङ् ह्रस्वात् सम्बुद्धेः इत्यनेन सः तस्य लोपः क्रियते तदानीमपि प्रत्ययलक्षणमादाय इदं सूत्रं तत्र प्रवर्तत एव। अतः नित्यत्वं भवति ह्रस्वस्य गुणः इति सूत्रस्य। अत एव कथे अत्र हि परत्वात् नित्यत्वात् च सम्बुद्धिगुणे कृते ह्रस्वात् परत्वं नास्ति। परन्तु एङ् ह्रस्वात् सम्बुद्धेः इति सूत्रस्य नित्यत्वं वक्तुं न शक्यते। यदि तत्र एङ् इति वर्णः नास्ति चेत् केवलं ह्रस्वान्तात् अङ्गात् परस्य सम्बुद्ध्यवयवस्य लोपः
लोपः इत्येव यदि सूत्रं कुर्यात् तर्हि इदानीं पश्यन्तु गुणे अकृते एङ् ह्रस्वा सम्बुद्धेः इति सूत्रं प्रवर्तते यतोहि तत्र इकारः अस्ति इति हेतोः यदि गुणः क्रियते तदानीं किं भवति हरे इति भवति एकारः किं ह्रस्वो वा एकारः न ह्रस्वः अतः ह्रस्वान्तात् अङ्गात् परस्य हलः सम्बुद्ध्यवयवस्य हलः लोपः इति वक्तुं न शक्यते परन्तु ह्रस्वस्य गुणः इत्यस्य तथा स्थितिः नास्ति सुप्रत्ययः अस्ति चेदपि प्रवर्तते सुप्रत्ययः लुप्तश्चेदपि प्रत्ययलक्षणम् आदाय प्रवर्तते यः कृतेपि प्रवर्तते अकृतेपि प्रवर्तते कृताकृतप्रसङ्गे नित्यं तत् नित्यं सूत्रम् इति उच्यते इत्थञ्च अनयोर्मध्ये नित्यं सूत्रं भवति ह्रस्वस्य गुणः इति सूत्रम् अनित्यसूत्रं भवति समयः जातो वा एङ् ह्रस्वात् सम्बुद्धेः इति अनित्यसूत्रं भवति इत्थञ्च इदानीं हरि प्लस् सु हे हरि प्लस् सु इति दशायां किं सूत्रं कर्तव्यं ह्रस्वस्य गुणः इति सूत्रं कर्तव्यं वा एङ् ह्रस्वात् सम्बुद्धेः इति सूत्रं कर्तव्यं वा इति चेत् परमपि सूत्रं ह्रस्वस्य गुणः इत्येव सूत्रं नित्यमपि सूत्रं तदेव सूत्रम् अतः तस्य बलवत्वम् अधिकम् इति हेतोः आदौ ह्रस्वस्य गुणः इत्यनेन गुणः क्रियते गुणे सति तत्र एकारः भवति यदि एङ् इति नोच्यते एङ् ह्रस्वात् सम्बुद्धेः इति सूत्रे एङ् इति यदि नोच्यते तर्हि तत्र हे हरे सु इत्यत्र सुलोपः न स्यात् अतः एङन्ताद् अङ्गादित्यपि वक्तव्यं ह्रस्वान्ताद् अङ्गादित्यपि वक्तव्यम् इत्थञ्च एङन्तात् ह्रस्वान्ताद् अङ्गात् परः यः सम्बुद्ध्यवयवः हल् वर्णः तस्य लोपः भवति इति सूत्रार्थः सिद्ध्यति इत्थञ्च एष एव विषयः एङ् ह्रस्वात् सम्बुद्धेः लोपविधायकं सूत्रं तस्य अर्थः तत्र अङ्गस्य इति अंशः कथं लभ्यते इति विचारः पुनः अङ्गस्य इत्यस्य किं प्रयोजनं हे कतरत्कुला इत्यत्र लोपवारणं पुनः एङ् ग्रहणं किमर्थम् इति एते विषयाः अत्र सन्ति इत्थञ्च हे राम हे रामौ हे रामाः इतः परं रामम् इति रूपं वक्तुम् अस्तु